श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। श्रीसिद्धिविनायकस्तोत्रम्। जयोस्तु ते गणपते देहि मे विपुलां मतिं। स्तवनं ते सदा कर्तुं स्फूर्तियच्छ ममानिशम्। प्रभुं मङ्गलमूर्तिं त्वां चन्द्रेन्द्रावपि ध्यायतः। यजतस्त्वां विष्णुशिवौ ध्यायतश्चाव्ययं सदा। विनायकं च प्राहुस्त्वां गजास्यं शुभदायकं। तन्नाम्ना विलयं यान्ति दोषाः कलिमलान्तका। त्वत्पदाब्जाङ्कितश्चाहं नमामि चरणौ तव। देवेशस्त्वं चैकदन्तो मद्विज्ञप्तिं शृणु प्रभो। कुरु त्वं मयि वात्सल्यं रक्ष मां सकलानिव। विघ्नेभ्यो रक्ष मां नित्यं कुरु मे चाखिलाक्रियाः। गौरीसुतस्त्वं गणेशः शृणु विज्ञापनं मम। त्वत्पादयोरनन्यार्थे याचे सर्वार्थरक्षणं। त्वमेव माता च पिता देवस्त्वं च ममाव्ययः। अनाथनाथस्त्वं देहि विभो मे वाञ्छितं फलम्। लम्बोदरस्त्वं गजास्यो विभो सिद्धिविनायकः। हेरम्बः शिवपुत्रस्त्वं विघ्नेशो नाथ बान्धवः। नागाननो भक्तपालो वरदस्त्वं दयां कुरु। सिन्दूरवर्णः परशु हस्तस्त्वं विघ्ननायकः। विश्वास्यं मङ्गलाधीशं विघ्नेशं परशुधरम्। दुरितारिं दीनबन्धुं सर्वेशं त्वां जना जगो। नमामि विघ्नहर्तारं वन्दे श्रीप्रमथाधिपम्। नमामि एकदन्तं च दीनबन्धुं नमाम्यहम्। नमनं शम्भुतनयं नमनं करुणालयं। नमस्तेऽस्तु गणेशाय स्वामिने च नमोऽस्तु ते। नमोऽस्तु देवराजाय वन्दे गौरीसुतं पुनः। नमामि चरणौ भक्त्या भालचन्द्रगणेशयोः। नैवास्त्याशा च मच्चित्ते त्वद्भक्तिस्तवनस्य च। भवेत्येव तु मच्चित्ते ध्यासा च तव दर्शने। अज्ञानश्चैव मूढोऽहं ध्यायामि चरणौ तव। दर्शनं देहि मे शीघ्रं जगदीश कृपां कुरु। बालकश्चाहमल्पज्ञः सर्वेषामसि चेश्वरः। पालकः सर्वभक्तानां भवसि त्वं गजानन। दरिद्रोऽहं भाग्यहीनः मच्चित्तं ते सुपादयोः। शरण्यं मामनन्यं ते कृपालो देहि दर्शनम्। इदं गणपते स्तोत्रं यः पठेत् सुसमाहितः। गणेश कृपया ज्ञान सिद्धिं स लभते धनम्। पठेद्यः सिद्धिदं स्तोत्रं देवं सम्पूज्य भक्तिमान्। कदापि बाध्यते भूत प्रेतादीनां च पीडया। पठित्वा स्तौति यः स्तोत्रमिदं सिद्धिविनायकम्। षण्मासै सिद्धिमाप्नोति न भवेदनृतं वचः। गणेशचरणौ नत्वा ब्रूते भक्तो दिवाकरः। जयोस्तु ते गणपते देहि मे विपुलां मतिं। स्तवनं ते सदा कर्तुं स्फूर्तियच्छ ममानिशम्। प्रभुं मङ्गलमूर्तिं त्वां
चन्द्रेन्द्रावपि ध्यायतः यजतस्त्वां विष्णुशिवौ ध्यायतश्चाव्ययं सदा विनायकं च प्राहुस्त्वां गजास्यं शुभदायकं तन्नाम्ना विलयं यान्ति दोषाः कलिमलान्तका त्वत्पदाब्जाङ्कितश्चाहं नमामि चरणौ तव देवेशस्त्वं चैकदन्तो मद्विज्ञप्तिं शृणु प्रभो कुरु त्वं मयि वात्सल्यं रक्ष मां सकलानिव विघ्नेभ्यो रक्ष मां नित्यं कुरु मे चाखिलाक्रियाः गौरीसुतस्त्वं गणेशः शृणु विज्ञापनं मम त्वत्पादयोरनन्यार्थे याचे सर्वार्थरक्षणं त्वमेव माता च पिता देवस्त्वं च ममाव्ययः अनाथनाथस्त्वं देहि विभो मे वाञ्छितं फलम् लम्बोदरस्त्वं गजास्यो विभो सिद्धिविनायकः हेरम्बः शिवपुत्रस्त्वं विघ्नेशो नाथ बान्धवः नागाननो भक्तपालो वरदस्त्वं दयां कुरु सिन्दूरवर्णः परशु हस्तस्त्वं विघ्ननायकः विश्वास्यं मङ्गलाधीशं विघ्नेशं परशुधरं दुरितारिं दीनबन्धुं सर्वेषां त्वां जना जगो नमामि विघ्नहर्तारं वन्दे श्रीप्रमथाधिपं नमामि एकदन्तं च दीनबन्धुं नमाम्यहं नमनं शम्भुतनयं नमनं करुणालयं नमस्तेऽस्तु गणेशाय स्वामिने च नमोऽस्तु ते नमोऽस्तु देवराजाय वन्दे गौरीसुतं पुनः नमामि चरणौ भक्त्या भालचन्द्रगणेशयोः नेवास्त्याशा च मच्चित्ते त्वद्भक्तिस्तवनस्य च भवेत्येव तु मच्चित्ते ध्यासा च तव दर्शने अज्ञानश्चैव मूढोऽहं ध्यायामि चरणौ तव दर्शनं देहि मे शीघ्रं जगदीश कृपां कुरु बालकश्चाहमल्पज्ञः सर्वेषामसि चेश्वरः पालकः सर्वभक्तानां भवसि त्वं गजानन दरिद्रोऽहं भाग्यहीनः मच्चित्तं ते सुपादयोः शरण्यं मामनन्यं ते कृपालो देहि दर्शनम् इदं गणपते स्तोत्रं यः पठेत् सुसमाहितः गणेश कृपया ज्ञान सिद्धिं स लभते धनम् पठेद्यः सिद्धिदं स्तोत्रं देवं सम्पूज्य भक्तिमान् कदापि बाध्यते भूत प्रेतादीनां च पीडया पठित्वा स्तौति यः स्तोत्रमिदं सिद्धिविनायकम् षण्मासै सिद्धिमाप्नोति न भवेदनृतं वचः गणेशचरणौ नत्वा ब्रूते भक्तो दिवाकरः जयोस्तु ते गणपते देहि मे विपुलां मतिं स्तवनं ते सदा कर्तुं स्फूर्तियच्छ ममानिशम् प्रभुं मङ्गलमूर्तिं त्वां चन्द्रेन्द्रावपि ध्यायतः यजतस्त्वां विष्णुशिवौ ध्यायतश्चाव्ययं सदा विनायकं च प्राहुस्त्वां गजास्यं शुभदायकं तन्नाम्ना विलयं यान्ति दोषाः कलिमलान्तका त्वत्पदाब्जाङ्कितश्चाहं नमामि चरणौ तव देवे
देवेशस्त्वं चैकदन्तो मद्विज्ञप्तिं शृणु प्रभो कुरु त्वं मयि वात्सल्यं रक्ष मां सकलानिव विघ्नेभ्यो रक्ष मां नित्यं कुरु मे चाखिला क्रियाः गौरीसुतस्त्वं गणेशः शृणु विज्ञापनं मम त्वत्पादयोरनन्यार्थे याचे सर्वार्थरक्षणं त्वमेव माता च पिता देवस्त्वं च ममाव्ययः अनाथनाथस्त्वं देहि विभो मे वाञ्छितं फलम् लम्बोदरस्त्वं गजास्यो विभो सिद्धिविनायकः हेरम्बः शिवपुत्रस्त्वं विघ्नेशो नाथ बान्धवः नागाननो भक्तपालो वरदस्त्वं दयां कुरु सिन्दूरवर्णः परशु हस्तस्त्वं विघ्ननायकः विश्वास्यं मङ्गलाधीशं विघ्नेशं परशुधरं दुरितारिं दीनबन्धुं सर्वेषां त्वां जना जगो नमामि विघ्नहर्तारं वन्दे श्रीप्रमथाधिपं नमामि एकदन्तं च दीनबन्धुं नमाम्यहम् नमनं शम्भुतनयं नमनं करुणालयं नमस्तेऽस्तु गणेशाय स्वामिने च नमोऽस्तु ते नमोऽस्तु देवराजाय वन्दे गौरीसुतं पुनः नमामि चरणौ भक्त्या भालचन्द्रगणेशयोः नेवास्त्याशा च मच्चित्ते त्वद्भक्तिस्तवनस्य च भवेत्येव तु मच्चित्ते ध्यासा च तव दर्शने अज्ञानश्चैव मूढोऽहं ध्यायामि चरणौ तव दर्शनं देहि मे शीघ्रं जगदीश कृपां कुरु बालकश्चाहमल्पज्ञः सर्वेषामसि चेश्वरः पालकः सर्वभक्तानां भवसि त्वं गजानन दरिद्रोऽहं भाग्यहीनः मच्चित्तं ते सुपादयोः शरण्यं मामनन्यं ते कृपालो देहि दर्शनम् इदं गणपते स्तोत्रं यः पठेत् सुसमाहितः गणेश कृपया ज्ञान सिद्धिं स लभते धनम् पठेद्यः सिद्धिदं स्तोत्रं देवं सम्पूज्य भक्तिमान् कदापि बाध्यते भूत प्रेतादीनां च पीडया पठित्वा स्तौति यः स्तोत्रमिदं सिद्धिविनायकम् षण्मासै सिद्धिमाप्नोति न भवेदनृतं वचः गणेशचरणौ नत्वा ब्रूते भक्तो दिवाकर जयोस्तु ते गणपते देहि मे विपुलां मतिं स्तवनं ते सदा कर्तुं स्फूर्तियच्छ ममानिशम् प्रभुं मङ्गलमूर्तिं त्वां चन्द्रेन्द्रावपि ध्यायतः यजतस्त्वां विष्णुशिवौ ध्यायतश्चाव्ययं सदा विनायकं च प्राहुस्त्वां गजास्यं शुभदायकम् तन्नाम्ना विलयं यान्ति दोषाः कलिमलान्तकः त्वत्पदाब्जाङ्कितश्चाहं नमामि चरणौ तव देवेशस्त्वं चैकदन्तो मद्विज्ञप्तिं शृणु प्रभो कुरु त्वं मयि वात्सल्यं रक्ष मां सकलानिव विघ्नेभ्यो रक्ष मां नित्यं कुरु मे चाखिला क्रियाः गौरीसुतस्त्वं गणेशः शृणु विज्ञापनं मम त्वत्पादयोरनन्यार्थे
याचे सर्वार्थरक्षणम् त्वमेव माता च पिता देवस्त्वं च ममाव्ययः अनाथनाथस्त्वं देहि विभो मे वाञ्छितं फलम् लम्बोदरस्त्वं गजास्यो विभो सिद्धिविनायकः हेरम्बः शिवपुत्रस्त्वं विघ्नेशो नाथ बान्धवः नागाननो भक्तपालो वरदस्त्वं दयां कुरु सिन्दूरवर्णः परशु हस्तस्त्वं विघ्ननायकः विश्वास्यं मङ्गलाधीशं विघ्नेशं परशुधरं दुरितारिं दीनबन्धुं सर्वेषां त्वां जना जगो नमामि विघ्नहर्तारं वन्दे श्रीप्रमथाधिपम् नमामि एकदन्तं च दीनबन्धुं नमाम्यहम् नमनं शम्भुतनयं नमनं करुणालयं नमस्तेऽस्तु गणेशाय स्वामिने च नमोऽस्तु ते नमोऽस्तु देवराजाय वन्दे गौरीसुतं पुनः नमामि चरणौ भक्त्या भालचन्द्रगणेशयोः नेवास्त्याशा च मच्चित्ते त्वद्भक्तिस्तवनस्य च भवेत्येव तु मच्चित्ते ध्यासा च तव दर्शने अज्ञानश्चैव मूढोऽहं ध्यायामि चरणौ तव दर्शनं देहि मे शीघ्रं जगदीश कृपां कुरु बालकश्चाहमल्पज्ञः सर्वेषामसि चेश्वरः पालकः सर्वभक्तानां भवसि त्वं गजानन दरिद्रोऽहं भाग्यहीनः मच्चित्तं ते सुपादयोः शरण्यं मामनन्यं ते कृपालो देहि दर्शनम् इदं गणपते स्तोत्रं यः पठेत् सुसमाहितः गणेश कृपया ज्ञान सिद्धिं स लभते धनम् पठेद्यः सिद्धिदं स्तोत्रं देवं सम्पूज्य भक्तिमान् कदापि बाध्यते भूत प्रेतादीनां च पीडया पठित्वा स्तौति यः स्तोत्रमिदं सिद्धिविनायकम् षण्मासै सिद्धिमाप्नोति न भवेदनृतं वचः गणेशचरणौ नत्वा ब्रूते भक्तो दिवाकरः जयोस्तु ते गणपते देहि मे विपुलां मतिम् स्तवनं ते सदा कर्तुं स्फूर्तियच्छ ममानिशम् प्रभुं मङ्गलमूर्तिं त्वां चन्द्रेन्द्रावपि ध्यायतः यजतस्त्वां विष्णुशिवौ ध्यायतश्चाव्ययं सदा विनायकं च प्राहुस्त्वां गजास्यं शुभदायकम् तन्नाम्ना विलयं यान्ति दोषाः कलिमलान्तकः त्वत्पदाब्जाङ्कितश्चाहं नमामि चरणौ तव देवेशस्त्वं चैकदन्तो मद्विज्ञप्तिं शृणु प्रभो कुरु त्वं मयि वात्सल्यं रक्ष मां सकलानिव विघ्नेभ्यो रक्ष मां नित्यं कुरु मे चाखिलाक्रियाः गौरीसुतस्त्वं गणेशः शृणु विज्ञापनं मम त्वत्पादयोरनन्यार्थे याचे सर्वार्थरक्षणम् त्वमेव माता च पिता देवस्त्वं च ममाव्ययः अनाथनाथस्त्वं देहि विभो मे वाञ्छितं फलम् लम्बोदरस्त्वं गजास्यो विभो सिद्धिविनायकः हेरम्बः शिवपुत्रस्त्वं विघ्नेशो नाथ बान्धवः
नागाननो भक्तपालो वरदस्त्वं दयां कुरु सिन्दूरवर्णः परशु हस्तस्त्वं विघ्ननायकः विश्वास्यं मङ्गलाधीशं विघ्नेशं परशुधरं दुरितारिं दीनबन्धुं सर्वेशं त्वां जना जगो नमामि विघ्नहर्तारं वन्दे श्रीप्रमथाधिपं नमामि एकदन्तं च दीनबन्धुं नमाम्यहम् नमनं शम्भुतनयं नमनं करुणालयं नमस्तेऽस्तु गणेशाय स्वामिने च नमोऽस्तु ते नमोऽस्तु देवराजाय वन्दे गौरीसुतं पुनः नमामि चरणौ भक्त्या भालचन्द्रगणेशयोः नेवास्त्याशा च मच्चित्ते त्वद्भक्तिस्तवनस्य च भवेत्येव तु मच्चित्ते ध्यासा च तव दर्शने अज्ञानश्चैव मूढोऽहं ध्यायामि चरणौ तव दर्शनं देहि मे शीघ्रं जगदीश कृपां कुरु बालकश्चाहमल्पज्ञः सर्वेषामसि चेश्वरः पालकः सर्वभक्तानां भवसि त्वं गजानन दरिद्रोऽहं भाग्यहीनः मच्चित्तं ते सुपादयोः शरण्यं मामनन्यं ते कृपालो देहि दर्शनम् इदं गणपते स्तोत्रं यः पठेत् सुसमाहितः गणेश कृपया ज्ञान सिद्धिं स लभते धनं पठेद्यः सिद्धिदं स्तोत्रं देवं सम्पूज्य भक्तिमान् कदापि बाध्यते भूत प्रेतादीनां च पीडया पठित्वा स्तौति यः स्तोत्रमिदं सिद्धिविनायकं षण्मासै सिद्धिमाप्नोति न भवेदनृतं वचः गणेशचरणौ नत्वा ब्रूते भक्तो दिवा जयोस्तु ते गणपते देहि मे विपुलां मतिं स्तवनं ते सदा कर्तुं स्फूर्तियच्छ ममानिशं प्रभुं मङ्गलमूर्तिं त्वां चन्द्रेन्द्रावपि ध्यायतः यजतस्त्वां विष्णुशिवौ ध्यायतश्चाव्ययं सदा विनायकं च प्राहुस्त्वां गजास्यं शुभदायकं तन्नाम्ना विलयं यान्ति दोषाः कलिमलान्तकः त्वत्पदाब्जाङ्कितश्चाहं नमामि चरणौ तव देवेशस्त्वं चैकदन्तो मद्विज्ञप्तिं शृणु प्रभो कुरु त्वं मयि वात्सल्यं रक्ष मां सकलानिव विघ्नेभ्यो रक्ष मां नित्यं कुरु मे चाखिलाक्रियाः गौरीसुतस्त्वं गणेशः शृणु विज्ञापनं मम त्वत्पादयोरनन्यार्थे याचे सर्वार्थरक्षणं त्वमेव माता च पिता देवस्त्वं च ममाव्ययः अनाथनाथस्त्वं देहि विभो मे वाञ्छितं फलं लम्बोदरस्त्वं गजास्यो विभो सिद्धिविनायकः हेरम्बः शिवपुत्रस्त्वं विघ्नेशो नाथ बान्धवः नागाननो भक्तपालो वरदस्त्वं दयां कुरु सिन्दूरवर्णः परशु हस्तस्त्वं विघ्ननायकः विश्वास्यं मङ्गलाधीशं विघ्नेशं परशुधरं दुरितारिं दीनबन्धुं सर्वेशं त्वां जना जगो नमामि विघ्नहर्तारं
वन्दे श्रीप्रमथाधिपम् नमामि एकदन्तं च दीनबन्धुं नमाम्यहम् नमनं शम्भुतनयं नमनं करुणालयं नमस्तेऽस्तु गणेशाय स्वामिने च नमोऽस्तु ते नमोऽस्तु देवराजाय वन्दे गौरीसुतं पुनः नमामि चरणौ भक्त्या भालचन्द्रगणेशयोः नेवास्त्याशा च मच्चित्ते त्वद्भक्तिस्तवनस्य च भवेत्येव तु मच्चित्ते ध्यासा च तव दर्शने अज्ञानश्चैव मूढोऽहं ध्यायामि चरणौ तव दर्शनं देहि मे शीघ्रं जगदीश कृपां कुरु बालकश्चाहमल्पज्ञः सर्वेषामसि चेश्वरः पालकः सर्वभक्तानां भवसि त्वं गजानन दरिद्रोऽहं भाग्यहीनः मच्चित्तं ते सुपादयोः शरण्यं मामनन्यं ते कृपालो देहि दर्शनम् इदं गणपते स्तोत्रं यः पठेत् सुसमाहितः गणेश कृपया ज्ञान सिद्धिं स लभते धनम् पठेद्यः सिद्धिदं स्तोत्रं देवं सम्पूज्य भक्तिमान् कदापि बाध्यते भूत प्रेतादीनां च पीडया पठित्वा स्तौति यः स्तोत्रमिदं सिद्धिविनायकं षण्मासै सिद्धिमाप्नोति न भवेदनृतं वचः गणेशचरणौ नत्वा ब्रूते भक्तो दिवाकर जयोस्तु ते गणपते देहि मे विपुलां मतिम् स्तवनं ते सदा कर्तुं स्फूर्तियच्छ ममानिशम् प्रभुं मङ्गलमूर्तिं त्वां चन्द्रेन्द्रावपि ध्यायतः यजतस्त्वां विष्णुशिवौ ध्यायतश्चाव्ययं सदा विनायकं च प्राहुस्त्वां गजास्यं शुभदायकम् तन्नाम्ना विलयं यान्ति दोषाः कलिमलान्तकः त्वत्पदाब्जाङ्कितश्चाहं नमामि चरणौ तव देवेशस्त्वं चैकदन्तो मद्विज्ञप्तिं शृणु प्रभो कुरु त्वं मयि वात्सल्यं रक्ष मां सकलानिव विघ्नेभ्यो रक्ष मां नित्यं कुरु मे चाखिलाक्रियाः गौरीसुतस्त्वं गणेशः शृणु विज्ञापनं मम त्वत्पादयोरनन्यार्थे याचे सर्वार्थरक्षणम् त्वमेव माता च पिता देवस्त्वं च ममाव्ययः अनाथनाथस्त्वं देहि विभो मे वाञ्छितं फलम् लम्बोदरस्त्वं गजास्यो विभो सिद्धिविनायकः हेरम्बः शिवपुत्रस्त्वं विघ्नेशो नाथ बान्धवः नागाननो भक्तपालो वरदस्त्वं दयां कुरु सिन्दूरवर्णः परशु हस्तस्त्वं विघ्ननायकः विश्वास्यं मङ्गलाधीशं विघ्नेशं परशुधरं दुरितारिं दीनबन्धुं सर्वेषां त्वां जना जगो नमामि विघ्नहर्तारं वन्दे श्रीप्रमथाधिपम् नमामि एकदन्तं च दीनबन्धुं नमाम्यहम् नमनं शम्भुतनयं नमनं करुणालयं नमस्तेऽस्तु गणेशाय स्वामिने च नमोऽस्तु ते नमोऽस्तु देवराजाय वन्दे गौरीसुतं पुनः
नमामि चरणौ भक्त्या भालचन्द्रगणेशयोः नेवास्त्यासा च मच्चित्ते त्वद्भक्तेस्तवनस्य च भवेत्येव तु मच्चित्ते ध्यासा च तव दर्शने अज्ञानश्चैव मूढोऽहं ध्यायामि चरणौ तव दर्शनं देहि मे शीघ्रं जगदीश कृपां कुरु बालकश्चाहमल्पज्ञः सर्वेषामसि चेश्वरः पालकः सर्वभक्तानां भवसि त्वं गजानन दरिद्रोऽहं भाग्यहीनः मच्चित्तं ते स्तुपादयोः शरण्यं मामनन्यं ते कृपालो देहि दर्शनम् इदं गणपते स्तोत्रं यः पठेत् सुसमाहितः गणेश कृपया ज्ञान सिद्धिं स लभते धनम् पठेद्यः सिद्धिदं स्तोत्रं देवं सम्पूज्य भक्तिमान् कदापि बाध्यते भूत प्रेतादीनां च पीडया पठित्वा स्तौति यः स्तोत्रमिदं सिद्धिविनायकं षण्मासै सिद्धिमाप्नोति न भवेदनृतं वचः गणेशचरणौ नत्वा ब्रूते भक्तो दिवा जयोस्तु ते गणपते देहि मे विपुलां मतिं स्तवनं ते सदा कर्तुं स्फूर्तियच्छ ममानिशम् प्रभुं मङ्गलमूर्तिं त्वां चन्द्रेन्द्रावपि ध्यायतः यजतस्त्वां विष्णुशिवौ ध्यायतश्चाव्ययं सदा विनायकं च प्राहुस्त्वां गजास्यं शुभदायकं तन्नाम्ना विलयं यान्ति दोषाः कलिमलान्तका त्वत्पदाब्जाङ्कितश्चाहं नमामि चरणौ तव देवेशस्त्वं चैकदन्तो मद्विज्ञप्तिं शृणु प्रभो कुरु त्वं मयि वात्सल्यं रक्ष मां सकलानिव विघ्नेभ्यो रक्ष मां नित्यं कुरु मे चाखिलाक्रियाः गौरीसुतस्त्वं गणेशः शृणु विज्ञापनं मम त्वत्पादयोरनन्यार्थे याचे सर्वार्थरक्षणं त्वमेव माता च पिता देवस्त्वं च ममाव्ययः अनाथनाथस्त्वं देहि विभो मे वाञ्छितं फलम् लम्बोदरस्त्वं गजास्यो विभो सिद्धिविनायकः हेरम्बः शिवपुत्रस्त्वं विघ्नेशो नाथ बान्धवः नागाननो भक्तपालो वरदस्त्वं दयां कुरु सिन्दूरवर्णः परशु हस्तस्त्वं विघ्ननायकः विश्वास्यं मङ्गलाधीशं विघ्नेशं परशुधरं दुरितारिं दीनबन्धुं सर्वेषां त्वां जना जगो नमामि विघ्नहर्तारं वन्दे श्रीप्रमथाधिपम् नमामि एकदन्तं च दीनबन्धुं नमाम्यहम् नमनं शम्भुतनयं नमनं करुणालयं नमस्तेऽस्तु गणेशाय स्वामिने च नमोऽस्तु ते नमोऽस्तु देवराजाय वन्दे गौरीसुतं पुनः नमामि चरणौ भक्त्या भालचन्द्रगणेशयोः नेवास्त्यासा च मच्चित्ते त्वद्भक्तेस्तवनस्य च भवेत्येव तु मच्चित्ते ध्यासा च तव दर्शने अज्ञानश्चैव मूढोऽहं ध्यायामि चरणौ तव दर्शनं देहि मे शीघ्रं
जगदीश कृपां कुरु। बालकश्चाहमल्पज्ञः सर्वेषामसि चेश्वरः। पालकः सर्वभक्तानां भवसि त्वं गजानन। दरिद्रोऽहं भाग्यहीनः मच्चित्तं ते सुपादयोः। शरण्यं मामनन्यं ते कृपालो देहि दर्शनम्। इदं गणपते स्तोत्रं यः पठेत् सुसमाहितः। गणेश कृपया ज्ञान सिद्धिं स लभते धनम्। पठेद्यः सिद्धिदं स्तोत्रं देवं सम्पूज्य भक्तिमान्। कदापि बाध्यते भूत प्रेतादीनां च पीडया। पठित्वा स्तौति यः स्तोत्रमिदं सिद्धिविनायकम्। षण्मासै सिद्धिमाप्नोति न भवेदनृतं वचः। गणेशचरणौ नत्वा ब्रूते भक्तो दिवाकरः।